ॐ श्रौत्रार्हन्ति जणैर्मुण्यैर्महर्षिभिर्हरिदिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। तत्र अस्मिन् चतुर्थे पाठे सर्वादौ अस्माभिः तावत् अशनायोदन्यधनाय बुभुक्षा पिपासा गर्धेषु इति सूत्रे तत्र दलकृत्यं यद् आरब्धं विगतपाठे तत्र यद् प्रत्युदाहरणं भवति तस्य रूपाणि उक्तानि अशनीयति इत्यादीनि, ततः उदकीयति, धनीयति इत्यादीनि सर्वाणि उदाहरणानि दृष्टानि। ततः परं तत्र अग्रिमं सूत्रम् अस्माभिः पठितम्। अश्वक्षीरवृषलवणानामात्मप्रीतौ क्यचि। नाम एते अश्वादयः ये शब्दाः अत्र पठिताः तेषां क्यचि परतः असुक् इति आगमः भवति। ततः अत्र वार्तिकमपि पठितम्। अश्ववृषयोः मैथुनेच्छायामेव अयम् असुगागमः भवति इति। अतः अश्वस्यति वडवा इति अश्वस्यति इति उदाहरणं दृष्टम्। मैथुनार्थम् अश्वम् इच्छति इत्यर्थः तस्य अस्माभिः दृष्टः। एवमेव वृषस्यति गौः नाम मैथुनार्थं वृषमिच्छति इति अर्थः च दृष्टः। ततः क्षीरलवणयोर्लालसायाम् इति अग्रिमं वार्तिकं पठितं। नाम लालसायां क्षीरशब्दस्य लवणशब्दस्य चापि असुक् इति प्रत्ययः वक्तव्यः। नाम लालसायाम् अर्थे एव वक्तव्यः इति। क्षीरस्यति बालः लवणस्यत्युष्ट्रः इति पठितम्। ततः परं सर्वप्रातिपदिकानां क्यचिलालसायां सुगसुकौ इति तत्र अग्रिमम् इदं वार्तिकं पठितं। नाम भाष्ये तत्र पक्षान्तरम् उपस्थाप्य नाम अपर आह कश्चन एवमपि प्रतिपादयति। सर्वाणि अपि यानि प्रातिपदिकानि सन्ति तेभ्यः क्यचि परतः लालसायां गम्यमानायां सुक् अपि च असुक् इत्येतौ आगमौ वक्तव्यौ इति। अतः दधिष्यति, दध्यस्यति, मधुस्यति, मध्वस्यति इति इमानि तत्र उदाहरणानि अस्माभिः दृष्टानि। ततः परम् अग्रे पठनीयमस्ति। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थम् आसन्। सर्वप्रातिपदिकानामिति इदमपि वार्तिकं लालसायां सर्वेषां प्रातिपदिकानां क्यज वक्तव्यः, तस्मिन् परे प्रकृतीनां सुगसुकौ च वक्तव्यौ इत्यर्थः। न चानेनैव वार्तिकेन सिद्धे क्षीरलवणयोर्लालसायामिति वार्तिकं व्यर्थमिति शङ्क्यं। क्षीरलवणयोः इति वार्तिकं कात्यायनीयं सर्वप्रातिपदिकानाम् इति तु मतान्तरमित्यदोषात्। एतच्च भाष्ये अपर आह इत्यनेन ध्वनितम्। एवं खलु। एतावत्पर्यन्तः च व्याख्याभागः पठितः। एतावांश्च विशेषः गते पाठे अस्मत्क्रमे प्रवृत्तः। अयं चतुर्थः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे नामधातुप्रकरणस्यास्य पञ्चमः पाठः आरब्धो भवति। तत्र अग्रे
अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। सूत्रं भवति काम्यच्च इति। सुपात्मनः क्यच इति सूत्रसमनन्तरम् इदं सूत्रं तत्र भवति अष्टाध्याय्याम्। तदेव कथयति व्याख्याता सुपात्मनः क्यच इत्युत्तरमिदं सूत्रं तदाह उक्तविषये इति। अस्तु, सूत्रार्थमपि पश्यामः, परन्तु सूत्रस्य पदविभागं कुर्मः। काम्यत् इति एकं पदम् अत्र भवति, नैव काम्यच् इत्येव भवति, चकारान्तम् एव पदं भवति। च इति अव्ययपदं भवति। तत्र सुपात्मनः क्यच इत्यस्मात् सुपः आत्मनः इति द्वयोः पदयोः अनुवर्तनं भवति। धातोः कर्मणः समानकर्तृकादिच्छायां वा इत्यतः कर्मणः इच्छायाम् इति एतत् पदद्वयं किञ्च वा इत्यपि अनुवर्तते। अतएव तत्र उक्तं खलु उक्तविषये काम्यच्च स्यात्। यः विषयः उक्तः सुपात्मनः क्यच इत्यत्र तस्मिन् विषये काम्य, तस्मिन् अर्थे काम्यच् इति प्रत्ययोऽपि भवति। क्यच् तु भवत्येव, काम्यच् इत्यपि भवति इति। प्रयोगाणां तथा दर्शनात्। पुत्रकाम्यति इति मूले विग्रहादिकं सर्वं तथैव अस्ति। पुत्रम् आत्मनः इच्छति, पुत्रकाम्यति, एवं खलु। कथयति कस्येत् संज्ञा तु न फलाभावात् लशकु अतद्धिते इत्युच्यते खलु। अयं तु तद्धितप्रत्ययोऽपि नास्ति, तर्हि इतसंज्ञा कुतो न स्यात् इति चेत् इतसंज्ञा सप्रयोजनिकैव भवति। अत्र इतसंज्ञां ककारस्य कृत्वा कार्यान्तरं किमपि न साधनीयमस्ति। कश्चन गुणनिषेधो वा क्वचित् वृद्धिनिषेधो वा इत्यादिकं नास्ति। अतः तादृशफलाभावात् ककारानुबन्धं व्यर्थं किमर्थं सूत्रकारः पठेत्? एवं खलु, व्यर्थं खलु स्यात् इति चेत् फलाभावात् प्रयोजनं नास्ति इति कृत्वा अयं ककाराः अत्र व्यर्थः स्यात्, व्यर्थः संज्ञापयति। अस्य इतसंज्ञा नास्ति, अस्य ककारस्य श्रवणं भवत्येव इति। एतादृशाः विषयाः अस्माभिः पूर्वमपि एचो यवायावः इत्यादिषु पठिताः सन्ति। अस्तु, कथयति इह यस्य हलः इति लोपो न अनर्थकत्वात्। कथयति काम्यचः एकदेशस्य यकारस्य अर्थाभावादित्यर्थः इति। तत्र नाम अर्थवदग्रहणेन अनर्थकस्य ग्रहणम् इति खलु उच्यते, एवं खलु। तर्हि तत्र यस्य हलः, यस्य इत्यत्र यकाराकारसङ्घातरूपः गृह्यते इति उक्तं खलु। तदेव मूले पश्यन्तु, यस्य इति सङ्घातग्रहणमित्युक्तम्, एवं खलु। परन्तु ततः पूर्वं व्याख्यात्रा इतोपि पक्षान्तरं स्थाप्यमानं वर्तते। पुत्रकाम्यति इत्यत्र भवन्तः मकारः यः हल् वर्तते, ततः परतः यः काम्यचः यकारः वर्तते, तस्य लोपविषयम् अत्र चिन्तयन्तु। नाम तस्य लोपस्य चर्चा अत्र क्रियमाणा अस्ति इति भावः, एवं खलु।
यस्य इति सङ्घातग्रहणं तत्र अस्माभिः पूर्वं पठितं खलु यङ्लुक् प्रकरणे क्षन्तव्यं यङन्तप्रकरणे इदं सोऽसु चाञ्चक्रे सोऽसु चिता इत्यादीनि रूपाणि साधितानि तत्र खलु हलः तत्र किमुक्तं हलः परस्य यशब्दस्य लोपः स्यात् आर्धधातुके इत्युच्यते एवं खलु तर्हि प्रकृते तत्र आर्धधातुके परे अथवा आर्धधातुके विषये इति अपि तत्र द्रष्टव्यं व्याख्याता कथयति ननु बेभिदिता इत्यत्रापि यकारस्य अनर्थकत्वात् लोपो न स्यात् इत्युच्यते इत्यतः यस्य इति यस्य हलः इत्यत्र यस्य इति यकाराकारसङ्घातग्रहणम् इति अनुपदमेव उक्तम् इत्यर्थः तथा च बेभिद्य इता इति स्थिते यङो यस्य सङ्घातस्य अर्थवत्वात् नाम यङः य इति सङ्घातः यः वर्तते अर्थवत्वं भवति यकारलोपो निर्बाधः तर्हि प्रकृते तथैव प्रकृते विगते प्रकृते तु काम्यजेकदेशस्य यस्य नाम यकाराकारसङ्घातरूपस्य य इति शब्दस्य यस्य अनर्थकत्वात् लोपो नेति भावः कुतः अर्थवदग्रहणेन अनर्थकस्य ग्रहणम् इत्युच्यते एवं खलु अतः प्रकृते यस्य हलः इत्येतस्य प्रवर्तनं न भवति इति अत्र तदपि अवधानं कर्तव्यं नाम तत्र आर्धधातुके इत्युच्यते खलु अतः पुत्रकाम्यति इत्यत्र तु काम्यजन्तात् परतः आर्धधातुकलकारः नास्ति खलु लट् इति अतः तत्र अयं विषयः न उच्यमानः अस्ति लकारान्तरेषु अयं विषयः उच्यमानः अस्ति लकारान्तरेषु यदि अयं विषयः उच्यमानः अस्ति तर्हि तु तत्सम्बद्धानि उदाहरणानि अपि अत्र देयानि खलु इति मम मनसि प्रचलत् अस्ति इह तत्र मूले उक्तं इह यस्य हलः इह नाम पुत्रकाम्य एतस्मात् परतः आर्धधातुकलकारः अथवा आर्धधातुकलकारविषये एषा व्यवस्था इत्यपि तत्र वक्तव्यं भवेदेव यद्यपि आर्धधातुकलकारोदाहरणं तु न दत्तं मूले तु लट एव उदाहरणं दत्तम् अतः तत्र अयं विचारः प्रवर्तते इति अहं चिन्तयन्नस्मि अस्तु ततः तर्हि अर्थवदग्रहणेन अनर्थकस्य ग्रहणम् इत्यनेन काम्यचः एकदेशस्य अनर्थकस्य य इत्येतस्य शब्दस्य ग्रहणं न भवति परन्तु अन्ये ये सार्थकाः भवन्ति तेषामेव ग्रहणं भवति इत्युक्तम् ततः रूपाणि वदामः पुत्रकाम्यति पुत्रकाम्यतः पुत्रकाम्यन्ति पुत्रकाम्यसि पुत्रकाम्यर्थः पुत्रकाम्यथ पुत्रकाम्यामि पुत्रकाम्यावः पुत्रकाम्यामः तदनन्तरं लिटि पुत्रकाम्याञ्चकार पुत्रकाम्याञ्चक्रतुः पुत्रकाम्याञ्चक्रुः पुत्रकाम्याञ्चकर्थ पुत्रकाम्याञ्चक्रतुः पुत्रकाम्याञ्चक्र पुत्रकाम्याञ्चकार पुत्रकाम्याञ्चकर पुत्रकाम्याञ्चकृव पुत्रकाम्याञ्चकृम भूलिटि पुत्रकाम्यां बभूव पुत्रकाम्यां बभूवतुः पुत्रकाम्यां बभूवुः पुत्रकाम्यां बभूविध पुत्रकाम्यां बभूवथुः पुत्रकाम्यां बभूव पुत्रकाम्यां बभूव पुत्रकाम्यां बभूविव पुत्रकाम्यां बभूविम सिरिटि पुत्रकाम्यामासा पुत्रकाम्यामासतुः पुत्रकाम्यामासुः पुत्रकाम्यामासिथ पुत्रकाम्यामासथुः पुत्रकाम्यामास पुत्रकाम्यामासा पुत्रकाम्यामासिव पुत्रकाम्यामासिम लुटि
पुत्रकाम्येता पुत्रकाम्येतारो पुत्रकाम्येतारः पुत्रकाम्येतासि पुत्रकाम्येतास्थः पुत्रकाम्येतास्था पुत्रकाम्येतास्मि पुत्रकाम्येतास्वः पुत्रकाम्येतास्मः लृटि पुत्रकाम्येष्यति पुत्रकाम्येष्यतः पुत्रकाम्येष्यन्ति पुत्रकाम्येष्यसि पुत्रकाम्येष्यथः पुत्रकाम्येष्यथा पुत्रकाम्येष्यामि पुत्रकाम्येष्यावः पुत्रकाम्येष्यामः लोटि पुत्रकाम्यतु पुत्रकाम्यतः पुत्रकाम्यन्तु पुनः वदामि पुत्रकाम्यतु पुत्रकाम्यतां पुत्रकाम्यतु पुत्रकाम्यतात् तातङ्गः पक्षे वक्तव्यं खलु द्विवचने पुत्रकाम्यतां बहुवचने पुत्रकाम्यन्तु मध्यमपुरुषे पुत्रकाम्य पुत्रकाम्यतात् पुत्रकाम्यतं पुत्रकाम्यत पुत्रकाम्यानि पुत्रकाम्याव पुत्रकाम्याम पुत्रकाम्याणि पुत्र अणत्वं स्यात् खलु रेफः अस्ति पुत्रकाम्याणि नैव भवेदेव खलु इति रेफानन्तरम् अकारः अस्ति ककारः अस्ति आकारः अस्ति मकारः अस्ति यकारः अस्ति आकारश्च अस्ति यकारः अपि हयवर्ट एवं लटि अटि अन्तर्भवत्येव खलु अतः अटकुवाङ्मम् इत्यनेन अणत्वं भवेत् खलु पुत्रकाम्याणि इति वक्तव्यं लोटि उत्तमपुरुषस्य एकवचनं पुत्रकाम्याणि पुत्रकाम्याव पुत्रकाम्याम ततः लङि अपुत्रकाम्यत् अपुत्रकाम्यताम् अपुत्रकाम्यन् अपुत्रकाम्यः अपुत्रकाम्यतम् अपुत्रकाम्यत अपुत्रकाम्यम् अपुत्रकाम्याव अपुत्रकाम्याम विधिनिङि पुत्रकाम्येत पुत्रकाम्येतां पुत्रकाम्येयुः पुत्रकाम्येः पुत्रकाम्येतं पुत्रकाम्येत पुत्रकाम्येयं पुत्रकाम्येव पुत्रकाम्यम आशीर्लिङि पुत्रकाम्यात् पुत्रकाम्यास्तां पुत्रकाम्यासुः पुत्रकाम्याः पुत्रकाम्यास्तं पुत्रकाम्यास्ता पुत्रकाम्यासं पुत्रकाम्यास्व पुत्रकाम्यास्म लुङि अपुत्रकाम्यीत अपुत्रकाम्यिष्टाम् अपुत्रकाम्यिषुः अपुत्रकाम्यीः अपुत्रकाम्यिष्टम् अपुत्रकाम्यिष्ट अपुत्रकाम्यिषम् अपुत्रकाम्यिष्व अपुत्रकाम्यिष्म ततः लृङि अपुत्रकाम्यिष्यत् अपुत्रकाम्यिष्यताम् अपुत्रकाम्यिष्यन् अपुत्रकाम्येष्यः अपुत्रकाम्यिष्यतम् अपुत्रकाम्यिष्यत अपुत्रकाम्यिष्यम् अपुत्रकाम्यिष्याव अपुत्रकाम्यिष्याम सम्यक् ततः अग्रे कथयति यशस्काम्यति मूले अस्ति खलु यशस्काम्यति सर्पिष्काम्यति कथयति सोपदादौ इति सत्वम् एवं खलु नाम पूर्वं पठितां सत्त्वव्यवस्थां स्मारयन् अस्ति विसर्जनीयस्य सः स्यात् अपदाद्योः कुप्वोः परयोः इत्युक्तं खलु अतः अत्र सकारः एव श्रूयते सम्यक् एवमेव तत्र सर्पिष्काम्यति इति अस्ति सर्पिष्काम्यति इत्यत्र तु विसर्गस्य षत्वं भवति तदर्थम् इणश्शः इति स्मर्तव्यम् इणः परस्य विसर्गस्य षकारः स्यात् पूर्वविषय नाम पाशकल्पककाम्येषु परतः सर्पिष्काम्यति इति च तत्र उदाहृतम् अस्माभिः अतः सा व्यवस्था तां व्यवस्थां नाम सत्त्वं षत्वं च स्मारयन् अस्ति एतत् प्रयोगद्वयं पुरस्कृत्य अतः यशः आत्मनः काम्यति इति यशस्काम्यति सर्पिः आत्मनः काम्यति इति सर्पिष्काम्यति यशस् इत्यपि नपुंसकलिङ्गे भवति शब्दः सर्पिस् इत्यपि नपुंसकलिङ्गे भवति शब्दः अस्तु रूपाणि कथयामः यशस्काम्यति यशस्काम्यतः यशस्काम्यन्ति यशस्काम्यसि यशस्काम्यर्थः यशस्काम्यथ यशस्काम्यामि यशस्काम्यावः यशस्काम्यामः इति लिटि तत्रापि क्रीलिटि यशस्काम्याञ्चकार यशस्काम्याञ्चक्रतुः यशस्काम्याञ्चक्रुः यशस्काम्याञ्चकर्थ यशस्काम्याञ्चक्रतुः यशस्काम्याञ्चक्र
यशस्काम्याञ्चकार यशस्काम्याञ्चकर यशस्काम्याञ्चकृव यशस्काम्याञ्चकृम भूरिडि यशस्काम्यां बभूव यशस्काम्यां बभूवतुः यशस्काम्यां बभूवुः यशस्काम्यां बभूविध यशस्काम्यां बभूवथुः यशस्काम्यां बभूव यशस्काम्यां बभूव यशस्काम्यां बभूविव यशस्काम्यां बभूविम असिलिटि यशस्काम्यामास यशस्काम्यामासतुः यशस्काम्यामासुः यशस्काम्यामासिथ यशस्काम्यामासत्थुः यशस्काम्यामास यशस्काम्यामास यशस्काम्यामासिव यशस्काम्यामासिम लुटि यशस्काम्यता यशस्काम्यतारो यशस्काम्यतारः यशस्काम्यतासि यशस्काम्यतास्थः यशस्काम्यतास्थ यशस्काम्यतास्मि यशस्काम्यतास्वः यशस्काम्यतास्मः लृटि यशस्काम्यिष्यति यशस्काम्यिष्यत्थः तः द्विवचने यशस्काम्यिष्यतः यशस्काम्यिष्यन्ति यशस्काम्यिष्यामि यशस्काम्यिष्यावः यशस्काम्यिष्यामः लोटि यशस्काम्यतु यशस्काम्यतात् यशस्काम्यतां यशस्काम्यन्तु यशस्काम्य यशस्काम्यतात् यशस्काम्यतं यशस्काम्यत यशस्काम्यानि यशस्काम्याव यशस्काम्याम लङि अयशस्काम्यत् अयशस्काम्यताम् अयशस्काम्यन् अयशस्काम्यः अयशस्काम्यत्तम् अयशस्काम्यत अयशस्काम्यम् अयशस्काम्याव अयशस्काम्याम विधिलिङि यशस्काम्येत् यशस्काम्येताम् यशस्काम्येयुः यशस्काम्येः यशस्काम्येतं यशस्काम्येत यशस्काम्येय यशस्काम्येयं यशस्काम्येव यशस्काम्येम ततः आशीर्लिङ्गि यशस्काम्यात् यशस्काम्यास्तां यशस्काम्यासुः यशस्काम्याः यशस्काम्यास्तं यशस्काम्यास्त यशस्काम्यासं यशस्काम्यास्व यशस्काम्यास्म लुङि अयशस्काम्यीत् अयशस्काम्यिष्टाम् अयशस्काम्यिषुः अयशस्काम्यीः अयशस्काम्यिष्टम् अयशस्काम्यिष्ट अयशस्काम्यिषम् अयशस्काम्यिष्व अयशस्काम्यिष्म लृङि अयशस्काम्यिष्यत् अयशस्काम्यिष्यत् द्विवचने पुनः वदामि अयशस्काम्यिष्यताम् अयशस्काम्यिष्यन् अयशस्काम्यिष्यः अयशस्काम्यिष्यतम् अयशस्काम्यिष्यत अयशस्काम्यिष्यम् अयशस्काम्यिष्याव अयशस्काम्यिष्याम सम्यक् अग्रे सर्पिष्काम्यति लटि सर्पिष्काम्यति सर्पिष्काम्यतः सर्पिष्काम्यन्ति सर्पिष्काम्यसि सर्पिष्काम्यथः सर्पिष्काम्यथ सर्पिष्काम्यामि सर्पिष्काम्यावः सर्पिष्काम्यामः लिटि सर्पिष्काम्याञ्चकार सर्पिष्काम्याञ्चक्रतुः सर्पिष्काम्याञ्चक्रुः सर्पिष्काम्याञ्चकर्थ सर्पिष्काम्याञ्चक्रतुः सर्पिष्काम्याञ्चक्र सर्पिष्काम्याञ्चकार सर्पिष्काम्याञ्चक्र सर्पिष्काम्याञ्चकृव सर्पिष्काम्याञ्चकृम भूलिडि सर्पिष्काम्यां बभूव सर्पिष्काम्यां बभूवतुः सर्पिष्काम्यां बभूवुः सर्पिष्काम्यां बभूविध सर्पिष्काम्यां बभूवथुः सर्पिष्काम्यां बभूव सर्पिष्काम्यां बभूव सर्पिष्काम्यां बभूविव सर्पिष्काम्यां बभूविम असिलिटि सर्पिष्काम्यामास सर्पिष्काम्यामासतुः सर्पिष्काम्यामासुः सर्पिष्काम्यामासिथ सर्पिष्काम्यामासतुः सर्पिष्काम्यामास सर्पिष्काम्यामास सर्पिष्काम्यामासिव सर्पिष्काम्यामासिम लुटि सर्पिष्काम्यिता सर्पिष्काम्यितारौ सर्पिष्काम्यितारः सर्पिष्काम्यितासि सर्पिष्काम्यितास्थः सर्पिष्काम्यितास्थ सर्पिष्काम्यितास्मि सर्पिष्काम्यितास्वः सर्पिष्काम्यितास्मः लृटि सर्पिष्काम्यिष्यति सर्पिष्काम्यिष्यतः सर्पिष्काम्यिष्यन्ति सर्पिष्काम्यिष्यसि सर्पिष्काम्यिष्यत्थः सर्पिष्काम्यिष्यथ सर्पिष्काम्यिष्यामि सर्पिष्काम्यिष्यावः सर्पिष्काम्यिष्यामः लोटि सर्पिष्काम्यतु सर्पिष्काम्यतः सर्पिष्काम्यतु सर्पिष्काम्यतात् सर्पिष्काम्यतां सर्पिष्काम्यन्तु सर्पिष्काम्या सर्पिष्काम्यतात् सर्पिष्काम्यतं सर्पिष्काम्यत सर्पिष्काम्यानि
नैव अत्र षकारेण नैव अणत्वं भविष्यति, षकारमपि निमित्तं भवति खलु। सर्पिष्काम्याणि सर्पिष्काम्याव सर्पिष्काम्याम लङि असर्पिष्काम्यत् असर्पिष्काम्यताम् असर्पिष्काम्यन् असर्पिष्काम्यः असर्पिष्काम्यतम् असर्पिष्काम्यत असर्पिष्काम्यम् असर्पिष्काम्याव असर्पिष्काम्याम विधिलिङि सर्पिष्काम्येत् सर्पिष्काम्येतां सर्पिष्काम्येयुः सर्पिष्काम्येः सर्पिष्काम्येतं सर्पिष्काम्येत सर्पिष्काम्येयं सर्पिष्काम्येव सर्पिष्काम्येम आशीलिङि सर्पिष्काम्यात् सर्पिष्काम्यास्तां सर्पिष्काम्यासुः सर्पिष्काम्याः सर्पिष्काम्यास्तं सर्पिष्काम्यास्तात् सर्पिष्काम्यासं सर्पिष्काम्यास्व सर्पिष्काम्यास्म लुङि असर्पिष्कामीत असर्पिष्काम्यिष्टाम् असर्पिष्काम्यिषुः असर्पिष्काम्यीः असर्पिष्काम्यिष्टम् असर्पिष्काम्यिष्टा असर्पिष्काम्यिषम् असर्पिष्काम्यिष्व असर्पिष्काम्यिष्म लृङि असर्पिष्काम्यिष्यत् असर्पिष्काम्यिष्यताम् असर्पिष्काम्यिष्यन् असर्पिष्काम्यिष्यः असर्पिष्काम्यिष्यतम् असर्पिष्काम्यिष्यत असर्पिष्काम्यिष्यम् असर्पिष्काम्यिष्याव असर्पिष्काम्यिष्याम इमानि अत्र रूपाणि भवन्ति। अग्रे उच्यते ननु किमात्मनः व्याख्यातारं पश्यामः। ननु किम् आत्मनः इच्छति किं काम्यते स्वः काम्यते इति कथम् एवं खलु पूर्वं किमुक्तं मान्ताव्ययानां न इत्यनुवृत्तेः इत्याह मान्ताव्ययेभ्योऽप्ययमिति मूले उक्तं खलु किं मान्ताव्ययेभ्योऽप्ययमिति अव्ययेभ्योऽपि अयं स्यादेव इति नाम काम्यच् तु भवत्येव इति भावः एवं खलु तत्र मान्तप्रकृतिकात् सुबन्तादव्ययाच्च केचन इति खलु पठितम्। नाम सः निषेधः केवलः क्यच विषये एव क्यचो विषये एव न तु काम्यचोपि विषये इति भावः। अतः अत्र तु भवत्येव किम् आत्मनः इच्छति किं काम्य नाम काम्यच प्रत्यये सति किं काम्य इति काम्यजन्तः धातुः अयं सम्पद्यते। स्वरात्मनः इच्छति स्वर्काम्या इति च तत्र भवति। रूपाणि वदामः किं काम्यति किं काम्यतः किं काम्यन्ति किं काम्यसि किं काम्यर्थः किं काम्यथ किं काम्यामि किं काम्यावः किं काम्यामः इति किं काम्याञ्चकार किं काम्याञ्चक्रतुः किं काम्याञ्चक्रुः किं काम्याञ्चकर्थ किं काम्याञ्चकृत्थुः किं काम्याञ्चक्र किं काम्याञ्चकार किं काम्याञ्चक्रुव किं काम्याञ्चकर किं काम्याञ्चक्रुव किं काम्याञ्चकृम भूलिटि किं काम्यां बभूव किं काम्यां बभूवतुः किं काम्यां बभूवुः किं काम्यां बभूविथ किं काम्यां बभूवथुः किं काम्यां बभूव किं काम्यां बभूव किं काम्यां बभूविव किं काम्यां बभूविम असिलिटि किं काम्यामास किं काम्यामासतुः किं काम्यामासुः किं काम्यामासिथ किं काम्यामासथुः किं काम्यामास किं काम्यामास किं काम्यामासिव किं काम्यामासिम ततः लुटि किं काम्यता किं काम्यतारौ किं काम्यतारः किं काम्यतासि किं काम्यतास्थः किं काम्यतास्थ किं काम्यतास्मि किं काम्यतास्वः किं काम्यतास्मः लृटि किं काम्यष्यति किं काम्यष्यतः किं काम्यष्यन्ति किं काम्यष्यसि किं काम्यष्यथः किं काम्यष्यथ किं काम्यष्यामि किं काम्यष्यावः किं काम्यष्यामः लोटि किं काम्यतु किं काम्यतात् किं काम्यतां किं काम्यन्तु किं काम्य किं काम्यतात् किं काम्यतं किं काम्यता किं काम्यानि किं काम्याव किं काम्याम लङि अकिं काम्यत् अकिं काम्यताम् अकिं काम्यन् अकिं काम्यः अकिं काम्यतम् अकिं काम्यत अकिं काम्यम् अकिं काम्याव अकिं काम्याम विधिलिङि किं काम्येत् किं काम्येतां किं काम्येयुः किं काम्येः किं काम्येतं किं काम्येत किं काम्येयं किं काम्येव किं काम्येम आशीर्लिङि
किङ्काम्यात् किङ्काम्यास्तां किङ्काम्यासुः किङ्काम्याः किङ्काम्यास्तं किङ्काम्यास्त किङ्काम्यासं किङ्काम्यास्व किङ्काम्यास्म लुङि अकिङ्कामीत् अकिङ्काम्यष्टाम् अकिङ्काम्येषुः अकिङ्कामीः अकिङ्काम्यष्टम् अकिङ्काम्यष्टा अकिङ्काम्येषम् अकिङ्काम्येष्व अकिङ्काम्यष्म लृङि अकिङ्काम्यष्यत् अकिङ्काम्यष्यताम् अकिङ्काम्यष्यन् अकिङ्काम्यष्यः अकिङ्काम्यष्यतम् अकिङ्काम्यष्यत अकिङ्काम्यष्यम् अकिङ्काम्यष्याव अकिङ्काम्यष्याम। समीचीनम्। एवमेव स्वः काम्यति इत्यपि खलु भवति। स्वः काम्यति स्वः काम्यतः स्वः काम्यन्ति स्वः काम्यसि स्वः काम्यथः स्वः काम्यथः स्वः काम्यामि स्वः काम्यावः स्वः काम्यामः लृटि क्षन्तव्यः लिटि क्रीन् लिटि स्वः काम्यान् चकार स्वः काम्यान् चक्रतुः स्वः काम्यान् चक्रुः स्वः काम्यान् चक्रथ स्वः काम्यान् चक्रतुः स्वः काम्यान् चक्र स्वः काम्यान् चकार स्वः काम्यान् चक्र स्वः काम्यान् चक्रिव स्वः काम्यान् चक्रिम भुविलिटि स्वः काम्यां बभूव स्वः काम्यां बभूवतुः स्वः काम्यां बभूवुः स्वः काम्यां बभूविध स्वः काम्यां बभूवतुः स्वः काम्यां बभूव स्वः काम्यां बभूव स्वः काम्यां बभूविव स्वः काम्यां बभूविम असिलिटि स्वः काम्यामास स्वः काम्यामासतुः स्वः काम्यामासुः स्वः काम्यामासिथ स्वः काम्यामासतुः स्वः काम्यामास स्वः काम्यामास स्वः काम्यामासिव स्वः काम्यामासिम लुटि स्वः काम्यिता स्वः काम्यितारौ स्वः काम्यितारः स्वः काम्यितासि स्वः काम्यितास्थः स्वः काम्यितास्थ स्वः काम्यितास्मि स्वः काम्यितास्वः स्वः काम्यितास्मः लृटि स्वः काम्यिष्यति स्वः काम्यिष्यतः स्वः काम्यिष्यन्ति स्वः काम्यिष्यसि स्वः काम्यिष्यत्थः स्वः काम्यिष्यथ स्वः काम्यिष्यामि स्वः काम्यिष्यावः स्वः काम्यिष्यामः लोटि स्वः काम्यतु स्वः काम्यतात् स्वः काम्यतां स्वः काम्यन्तु स्वः काम्य स्वः काम्यतात् स्वः काम्यतं स्वः काम्यत स्वः काम्यानि स्वः काम्याव स्वः काम्याम। ततः लङि लोटि युक्तानि खलु इदानीं लङि स्वः काम्यत् अस्वः काम्यत् अस्वः काम्यताम् अस्वः काम्यन् अस्वः काम्यम् अस्वः काम्यः अस्वः काम्यतम् अस्वः काम्यत अस्वः काम्यम् अस्वः काम्याव अस्वः काम्याम विधिलिङि स्वः काम्येत् स्वः काम्येतां स्वः काम्येयुः स्वः काम्येः स्वः काम्येतं स्वः काम्येत स्वः काम्येयं स्वः काम्येव स्वः काम्येम आशीर्लिङि स्वः काम्यात् स्वः काम्यास्तां स्वः काम्यासुः स्वः काम्याः स्वः काम्यास्तं स्वः काम्यास्ता स्वः काम्यासं स्वः काम्यास्व स्वः काम्यास्म। ततः लुङि अस्वः काम्येत् अस्वः काम्येष्टाम् अस्वः काम्येषुः अस्वः काम्येः अस्वः काम्येष्टम् अस्वः काम्येष्टा अस्वः काम्येषम् अस्वः काम्येष्व अस्वः काम्येष्म लृङि अस्वः काम्येष्यत् अस्वः काम्येष्यताम् अस्वः काम्येष्यन् अस्वः काम्येष्यम् अस्वः काम्येष्यतम् अस्वः काम्येष्यत अस्वः काम्येष्यम् अस्वः काम्येष्याव अस्वः काम्येष्याम। समीचीनम्। इति इमानि रूपाणि भवन्ति। काम्यच्च इति सूत्रगतश्च एतावान् विशेषः भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः त्यज्विधायकम् उपमानादाचारे इत्यस्ति। उपमानात् इति पञ्चम्यन्तम् आचारे इति सप्तम्यन्तम्। तत्र कथयति सुप आत्मनः क्यच् इत्यतः सुपित्यतनो वर्तते धातोः कर्मणः समानकृतकादिच्छायां वा इत्यतः कर्मण इति तदाह उपमानात् कर्मण इत्यादिना सूत्रार्थः अवलोक्यताम्। उपमानात् कर्मणः सुबन्तात् आचारे क्यच् स्यात्। इदानीं कर्म अत्र उपमानभूतम् अपेक्षितम् अथवा उपमानरूपम् अपेक्षितम्। उपमानं नाम किम् उपमेयो नाम च कः इति उपमानानि सामान्यवचने हि इत्यत्र उपमितं व्याघ्राद्भिः सामान्य
सामान्यप्रयोगे इत्यत्र च अस्माकं तत्र समासेषु एषा स्पष्टता जाता वर्तते। उदाहरणेन इतोपि विषयः स्फुटीभविष्यति। तदेव कथयति व्याख्याता उपमानं यत्कर्मकारकं तद्वृत्तेः सुबन्तादित्यर्थः। किमुदाह्रियते? पुत्रमिव आचरति पुत्रीयति छात्रम् इति। एवं खलु? नाम पुत्रः यः वर्तते तद्वत् आचरति, अथवा शिष्यः यः वर्तते तस्मिन् पुत्रवत् व्यवहरति। इव इति ग्रहणसामर्थ्यात् उपमानविषयः अत्र गम्यते। उपमानवाचकः अत्र इव इति शब्दः। कथयति पुत्रमिव इति व्याख्याता कथयति धातोः कर्मणः इति वा इति अनुवृत्तिरनेन सूचिता। नाम पक्षे वाक्यमपि भवति इति। पुत्रम् इव आचरति, पुत्रीयति, पुत्रीयति छात्रं। तदेव कथयति छात्रं पुत्रत्वेन उपचरति इत्यर्थः। वस्तुतः अयमेव अर्थः युज्यते। नाम यः छात्रः वर्तते तं पुत्रत्वेन उपचरति। नाम एषः पुत्र इव अस्ति, भेदो नाम यथा पुत्रः तद्वद् अयम् इति भावः। उपमानवाचकं कर्मपदं सुबन्तम् अत्र पुत्रम् इत्येव भवति। एवं खलु? रूपेषु भेदः नास्ति। रूपं तु पुत्रमात्मनः इच्छति इत्यत्र यथा रूपाणि उक्तानि पुत्रीय इति केजन्तस्य धातोः, तद्वदेव अत्रापि रूपाणि भवन्ति। अतः रूपाणि पुनः न वदामः, रूपाणि पूर्वमुक्तानि सन्ति। यानि रूपाणि अग्रे पूर्वं नोक्तानि सन्ति तानि तु वदिष्यामः। समीचीनम्। इदानीम् अग्रे उदाहरणान्तरं कथयति विष्णूयति द्विजम्। कथयति द्विजं विष्णुत्वेन उपचरति इत्यर्थः। द्विजः उत्तमः अस्ति, महान् अस्ति, अतः तं विष्णुत्वेनैव पश्यन्नस्ति इति। एवं खलु? अस्य रूपाणि वदामः। अत्र विष्णु इत्येतस्मात् क्यचि सति क्यचि च इत्यनेन दीर्घो भवति। विष्णु इत्यत्र यः तेन न तेन तु अकारस्य अथवा तेन तु तत्र इत्थं खलु विधीयते। अकृसार्वधातुयोर्दीर्घः इत्यनेन प्रकृते विष्णु इत्यत्र णकारोत्तरवर्ती यः उकारः तस्य दीर्घो भवति। रूपाणि वदामः। लटि विष्णूयति, विष्णूयतः, विष्णूयन्ति, विष्णूयसि, विष्णूयत्थः, विष्णूयथ, विष्णूयामि, विष्णूयावः, विष्णूयामः। लिटि क्रीलिटि विष्णूयाञ्चकार, विष्णूयाञ्चक्रतुः, विष्णूयाञ्चक्रुः, विष्णूयाञ्चकर्थ, विष्णूयाञ्चक्रतुः, विष्णूयाञ्चक्र, विष्णूयाञ्चकार, विष्णूयाञ्चक्र, विष्णूयाञ्चकृव, विष्णूयाञ्चकृम। भुविलिटि विष्णूयां बभूव, विष्णूयां बभूवतुः, विष्णूयां बभूवुः, विष्णूयां बभूविध, विष्णूयां बभूवथुः, विष्णूयां बभूव, विष्णूयां बभूव, विष्णूयां बभूविव, विष्णूयां बभूविम। असिलिटि विष्णूयामास, विष्णूयामासतुः, विष्णूयामासुः, विष्णूयामासिथ, विष्णूयामासतुः, विष्णूयामास, विष्णूयामास, विष्णूयामासिव, विष्णूयामासिम। लुटि विष्णूयिता, विष्णूयितारौ, विष्णूयितारः, विष्णूयितासि, विष्णूयितास्थः, विष्णूयितास्थ, विष्णूयितास्मि, विष्णूयितास्वः, विष्णूयितास्मः। लृटि विष्णूयिष्यति, विष्णूयिष्यतः, विष्णूयिष्यन्ति, विष्णूयिष्यसि, विष्णूयिष्यथः, विष्णूयिष्यथ, विष्णूयिष्यामि, विष्णूयिष्यावः, विष्णूयिष्यामः। लोटि विष्णूयतु, विष्णूयतात्, विष्णूयतां, विष्णूयन्तु, विष्णूया, विष्णूयतात्, विष्णूयतं, विष्णूयत, विष्णूयानि, विष्णूयाव, विष्णूयाम। अत्र लोटि उत्तमपुरुषस्य एकवचने णत्वन्न णकारेण व्यवधानकारणात्। नाम नेर्नत्वन्न, विष्णु इत्यत्र तु णत्वं भवत्येव। अस्तु। लङि
अविष्णूयत् अविष्णूयताम् अविष्णूयन् अविष्णूयः अविष्णूयतम् अविष्णूयत अविष्णूयम् अविष्णूयाव अविष्णूयाम विधिनी विष्णूयेत् विष्णूयेतां विष्णूयेयुः विष्णूयेः विष्णूयेतं विष्णूयेत विष्णूयेयं विष्णूयेव विष्णूयेम आश्लिनी विष्णूयात् विष्णूयास्तां विष्णूयासुः विष्णूयाः विष्णूयास्तं विष्णूयास्त विष्णूयासं विष्णूयास्व विष्णूयास्म लुङि अविष्णूयीत् अविष्णूयिष्टाम् अविष्णूयिषुः अविष्णूयीः अविष्णूयिष्टम् अविष्णूयिष्ट अविष्णूयिषम् अविष्णूयिष्व अविष्णूयिष्म लृङि अविष्णूयिष्यत् अविष्णूयिष्यताम् अविष्णूयिष्यन् अविष्णूयिष्यः अविष्णूयिष्यतम् अविष्णूयिष्यत अविष्णूयिष्यम् अविष्णूयिष्याव अविष्णूयिष्याम एवं खलु एवमेव अन्यानि अपि रूपाणि तत्र वक्तुं शक्यन्ते अथवा कल्पयितुं शक्यन्ते। अत्र वार्तिकम् अधिकरणात् चेति वक्तव्यम् नाम पूर्वं किमुक्तम् उपमानात् कर्मणः सुबन्तात् आचारार्थे एवम् आचारार्थे क्यच् स्यात् पुत्रमिव आचरति पुत्री इति पठितं खलु तत्र आचारार्थः अस्ति सर्वमस्ति परन्तु कर्मणः इत्युक्तम् अत्र अधिकरणात् इत्यपि वक्तव्यं नाम तर्हि सूत्रार्थः कथम् उपमानात् अधिकरणात् नाम अधिकरणवाचकात् सुबन्तात् आचारार्थे क्यच् स्यात् इत्यपि अर्थो भविष्यति। व्याख्याता कथयति उपमानभूतादधिकरणवृत्तेरपि सुबन्तादाचारे क्यचिति वक्तव्यमित्यर्थः। तत्र उदाह्रियते प्रासादीयति कुट्यां भिक्षुः सम्यक् व्याख्याता कथयति पश्यन्तु कुट्याम् इति नाम प्रासादे इव कुट्यां हृष्टो वर्तते इत्यर्थः नाम प्रासादः नाम राजगृहं खलु तत्र यथा हृष्टाः हर्षयुक्ताः भवन्ति जनाः तद्वद् अयं कुट्यामेव हर्षयुक्तः वर्तते कुटी नाम कुटीरः इति एकम् उदाहरणं कुटीयति प्रासादे एवं खलु प्रासादीयति कुट्यां भिक्षुः कुटीयति प्रासादे कश्चन खिन्नः अथवा क्लिष्टः तत्र अग्रे व्याख्याता कथयति पश्यन्तु कुटीयति प्रासादे कुट्याम् इव प्रासादे क्लिष्टो वर्तते इत्यर्थः नाम प्रासादे अपि सन् कश्चन तथा तत्र तस्य अनुकूलाः व्यवस्थाः न सन्ति अथवा सः अनुकूलं तत्र किमपि आचरितुं न शक्नोति अतः अथवा तस्मिन् नाम बन्धनानि बहूनि प्रतिबन्धाः बहवः स्थापिताः वर्तन्ते अतः तस्य राजभवने अपि कुटीवदेव क्लेशः जायमानः अस्ति इति भावः अत एव उक्तवान् व्याख्याता कुट्यामेव प्रासादे क्लिष्टो वर्तते इत्यर्थः प्रासादयति कुट्यां भिक्षुः एवं खलु अस्य तत्र प्रासादे इव कुट्यां हृष्टो भवति इति तत्र विग्रहः क्रियते अतः प्रासाद तत्र अधिकरणत्वं भजते खलु अतः तस्मादपि क्यच् भवेत् परन्तु उपमानादाचारे इति तु भवत्येव कुटीयति प्रासादे अस्यापि विग्रहः उक्तः कुट्याम् इव प्रासादे क्लिष्टो भवति इति विग्रहः उभयत्रापि अवगन्तव्यः अत्र कुटी अधिकरणं भवति प्रासादयति चेत् प्रासादः अधिकरणं भवति इति भावः रूपाणि कथयामः प्रासादयति प्रासादयतः प्रासादीयति प्रासादीयतः प्रासादीयन्ति क्यचित् इत्यादिकं सर्वं द्रष्टव्यं प्रासादीयसि प्रासादीयथः प्रासादीयथ
प्रासादीयामि प्रासादीयावः प्रासादीयामः लिटि क्रीं लिटि प्रासादीयान् चकार प्रासादीयान् चक्रतुः प्रासादीयान् चक्रुः प्रासादीयान् चकर्थ प्रासादीयान् चक्रतुः प्रासादीयान् चक्र प्रासादीयान् चकार प्रासादीयान् चक्र प्रासादीयान् चक्रुः प्रासादीयान् चक्रुः बहुलिटि प्रासादीयां बभूव प्रासादीयां बभूवतुः प्रासादीयां बभूवुः प्रासादीयां बभूविध प्रासादीयां बभूवथुः प्रासादीयां बभूव प्रासादीयां बभूव प्रासादीयां बभूविव प्रासादीयां बभूविम असिलिटि प्रासादीयामास प्रासादीयामासतुः प्रासादीयामासुः प्रासादीयामासिथ प्रासादीयामासथुः प्रासादीयामास प्रासादीयामास प्रासादीयामासिव प्रासादीयामासिम लुटि प्रासादीयिता प्रासादीयितारौ प्रासादीयितारः प्रासादीयितासि प्रासादीयितास्थः प्रासादीयितास्थ प्रासादीयितास्मि प्रासादीयितास्वः प्रासादीयितास्मः लृटि प्रासादीयिष्यति प्रासादीयष्यतः प्रासादीयिष्यन्ति प्रासादीयिष्यसि प्रासादीयष्यथः प्रासादीयष्यथ प्रासादीयिष्यामि प्रासादीयिष्यावः प्रासादीयिष्यामः लोटि प्रासादीयतु प्रासादीयतात् प्रासादीयतां प्रासादीयन्तु प्रासादीया प्रासादीयतात् प्रासादीयतं प्रासादीयत प्रासादीयानि प्रासादीयाव प्रासादीयाम ततः भुविलिटि प्रासादीयां बभूव प्रासादीयां बभूवतुः प्रासादीयां बभूवुः प्रासादीयां बभूविध प्रासादीयां बभूवथुः प्रासादीयां बभूव प्रासादीयां बभूव प्रासादीयां बभूविव प्रासादीयां बभूविम असिलिटि प्रासादीयामास प्रासादीयामासतुः प्रासादीयामासुः प्रासादीयामासिथ प्रासादीयामासथुः प्रासादीयामास प्रासादीयामास प्रासादीयामासिव प्रासादीयामासिम लुटि प्रासादीयिता प्रासादीयितारौ प्रासादीयितारः प्रासादीयितासि प्रासादीयितास्थः प्रासादीयितास्थ प्रासादीयितास्मि प्रासादीयितास्वः प्रासादीयितास्मः लृटि प्रासादीयिष्यति प्रासादीयिष्यतः प्रासादीयिष्यन्ति प्रासादीयिष्यसि प्रासादीयिष्यथः प्रासादीयिष्यथ प्रासादीयिष्यामि प्रासादीयिष्यावः प्रासादीयिष्यामः लोटि प्रासादीयतु प्रासादीयतात् प्रासादीयतां प्रासादीयन्तु प्रासादीय प्रासादीयतात् प्रासादीयतं प्रासादीयत प्रासादीयानि प्रासादीयाव प्रासादीयाम लङि अप्रासादीयत् अप्रासादीयताम् अप्रासादीयन् अप्रासादीयः अप्रासादीयतम् अप्रासादीयत अप्रासादीयम् अप्रासादीयाव अप्रासादीयाम विधिलिङि प्रासादीयेत् प्रासादीयेतां प्रासादीयेयुः प्रासादीयेः प्रासादीयेतं प्रासादीयेत प्रासादीयेयं प्रासादीयेव प्रासादीयेम आशीर्लिङ्गि प्रासादीयात् प्रासादीयास्तां प्रासादीयासुः प्रासादीयाः प्रासादीयास्तं प्रासादीयास्त प्रासादीयासं प्रासादीयास्व प्रासादीयास्म ततः लुङि अप्रासादीयीत् अप्रासादीयिष्टाम् अप्रासादीयिषुः अप्रासादीयीः अप्रासादीयिष्टाम् अप्रासादीयिष्ट अप्रासादीयिषम् अप्रासादीयिष्व अप्रासादीयिष्म लृङि अप्रासादीयिष्यत् अप्रासादीयिष्यताम् अप्रासादीयिष्यन् अप्रासादीयिष्यः अप्रासादायिष्यतम् अप्रासादीयिष्यत अप्रासादीयिष्यम् अप्रासादीयिष्याव अप्रासादीयिष्याम सम्यक् एवमेव कुटीयति प्रासादे भिक्षुः इत्यत्रापि
तदेव क्यजन्तः उपमानादाचारे इत्येतस्मिन् अर्थे कुटीय इति धातुः भवति। अत्र लटि कुटीयति कुटीयतः कुटीयन्ति कुटी इति ईकारान्तः अत्र शब्दः भवति एवं खलु। तस्मात् क्यचि लटि कुटीयति कुटीयतः कुटीयन्ति कुटीयसि कुटीयत्थः कुटीयथ कुटीयामि कुटीयावः कुटीयामः। ततः लृटि क्षन्तव्यं लिटि तत्रापि क्रीं लिटि कुटीयाञ्चकार कुटीयाञ्चक्रुतुः कुटीयाञ्चक्रुः कुटीयाञ्चकर्थ कुटीयाञ्चक्रतुः कुटीयाञ्चक्र कुटीयाञ्चकार कुटीयाञ्चकृव कुटीयाञ्चकृम कुटीयाञ्चकृव कुटीयाञ्चकृम बहुलिटि कुटीयां बभूव कुटीयां बभूवतुः कुटीयां बभूवुः कुटीयां बभूविथ कुटीयां बभूवथुः कुटीयां बभूव कुटीयां बभूव कुटीयां बभूविव कुटीयां बभूविम असिलिटि कुटीयामास कुटीयामासतुः कुटीयामासुः कुटीयामासिथ कुटीयामासतुः कुटीयामास कुटीयामास कुटीयामासिव कुटीयामासिम लुटि कुटीयिता कुटीयितारौ कुटीयितारः कुटीयितासि कुटीयितास्थः कुटीयितास्थ कुटीयितास्मि कुटीयितास्वः कुटीयितास्मः लृटि कुटीयिष्यति कुटीयिष्यतः कुटीयिष्यन्ति कुटीयिष्यसि कुटीयिष्यथः कुटीयिष्यथ कुटीयिष्यामि कुटीयिष्यावः कुटीयिष्यामः लोटि कुटीयतु कुटीयतात् कुटीयतां कुटीयन्तु कुटीय कुटीयतात् कुटीयतं कुटीयत कुटीयानि कुटीयाव कुटीयाम लङि अकुटीयत् अकुटीयत् अकुटीयताम् अकुटीयन् अकुटीयः अकुटीयतम् अकुटीयत अकुटीयम् अकुटीयाव अकुटीयाम विधिलिङि कुटीयेत् कुटीयेतां कुटीयेयुः कुटीयेः कुटीयेतं कुटीयेत कुटीयेयं कुटीयेव कुटीयेम आशीर्लिङि कुटीयात् कुटीयास्तां कुटीयासुः कुटीयाः कुटीयास्तं कुटीयास्त कुटीयासं कुटीयास्व कुटीयास्म लुङि अकुटीयीत् अकुटीयिष्टाम् अकुटीयिषुः अकुटीयीः अकुटीयिष्टम् अकुटीयिष्ट अकुटीयिषम् अकुटीयिष्व अकुटीयिष्म लृङि अकुटीयिष्यत् अकुटीयिष्यताम् अकुटीयिष्यन् अकुटीयिष्यः अकुटीयिष्यतम् अकुटीयिष्यत अकुटीयिष्यम् अकुटीयिष्याव अकुटीयिष्याम ओके अस्तु क्षन्तव्यः। अग्रे इदानीं कः विशेषः अस्ति इति पश्यामः। आम् अग्रे इदानीं सूत्रान्तरं वर्तते। क्यच् पठितः काम्यच् पठितः अधुना क्यङ् पठिष्यते। साक्षात् अग्रिममेव सूत्रं भवति। उपमानादाचारे एतस्मात् अनन्तरं विद्यमानं कर्तुः क्यङ् सलोपश्च इति समीचीनं। कर्तुः कर्तृ इति ऋकारान्तस्य पञ्चम्यन्तम् इदं पदं भवति। क्यङ् इति विधीयमानं प्रथमान्तं सलोपश्च इति च प्रकृते पदद्वयं भवति। सः इति लोपः इति च लोपः इति च इति च इति चिन्तयामि। पश्यामः व्याख्याता किं कथयति। वक्ष्यति अग्रे वक्ष्यति व्याख्याता स इति लुप्तषष्ठीकं पृथक् पदम् इति वक्ष्यति अग्रे। अतः प्रथमं पदं सूत्रे कर्तुः भवति, द्वितीयं क्यङ् भवति, तृतीयं सः नाम सस्य नाम सकारस्य इति भावः। लोपः च कर्तुः क्यङ् सः स लोपः कर्तुः क्यङ् स लोपः च इति पञ्चपदानि सूत्रे वर्तन्ते। अस्तु व्याख्यातारं पश्यामः किं कथयति। कर्तुरित्यावर्तते। कर्तुः कर्तुः इति अत्र द्विः पठ्यते। अग्रे
कर्तुः क्यङ् इत्येकं वाक्यम्, अत्र कर्तुः इति पञ्चम्यन्तम् उपमानादाचारे इत्यनुवर्तते। धातोः कर्मणः समानकर्तृकादिच्छायां वा इत्यतः वा इति च तदाह उपमानादिति। उपमानं तत्र मूले सूत्रार्थः पठनीयः। उपमानात् कर्तुः, उपमानवाचकः कः भविष्यति? कर्ता भविष्यति। सुबन्तात् आचारे क्यं वा स्यात्, एवं खलु व्याख्याता वदति। उपमानं यत् कर्तृकारकं तद्वृत्तेः सुबन्तादित्यर्थः, एवं खलु। कर्तुः सलोपश्चिति द्वितीयं वाक्यं। चकारः तुपर्यायो भिन्नक्रमः, सः इति लुप्तषष्ठीकं पृथक्पदं। कर्तुरिति षष्ठिन्तस्य विशेषणं तदन्तविधिः। तदाह सान्तस्य लोपस्त्विति। मूले पश्यन्तु, सान्तस्य तु कर्तृवाचकस्य लोपो वा स्यात्। सकारान्तं यदि कर्तृवाचकं किमपि पदं तस्य तु लोपः विकल्पेन भवति इति क्यङि परतः, एवं खलु। अग्रे कथयति, एतच्च महाभाष्ये स्पष्टं। महाभाष्ये एवं तत्र सर्वमपि विवरणम् उच्यते। तत्रत्यः एव विषयः अत्र सङ्कलय्य सूत्रार्थत्वेन उक्तः वर्तते। नाम सूत्रस्य अयमभिप्रायः इति महाभाष्ये स्पष्टीकृतं वर्तते इति भावः। सूत्रस्य अयमभिप्रायः अयमर्थः भवति इति भावः। मूले कथयति, क्यं वा इत्युक्तेः पक्षे वाक्यम्, एवं खलु। वा इत्यस्यापि अनुवर्तनं वर्तते, अतः धातोः कर्मणः समानकर्तृकादिच्छायां वा इति, अतः पक्षवाक्यमपि भवति इति भावः। कथयति, सान्तस्य लोपस्तु क्यं सन्नियोगशिष्टः। नाम क्यङि परतः, क्यङि सत्येव सान्तस्य लोपविकल्पः। लोपो वा स्यात् इत्युक्तं खलु। अतः क्यं परतः अपेक्षितः। क्यं नास्ति चेत् न। स च व्यवस्थितः। कथयति, क्यङि सलोपविकल्पः सर्वत्र स्यात् इत्यतः आह स च व्यवस्थितः इति कथयति। सान्तस्य सलोप इत्यर्थः, एवं खलु। व्यवस्थितः नाम व्यवस्थितविभाषा अस्ति एषा। व्यवस्थितविभाषा च अस्माभिः पूर्वं पठितैव अस्ति। कथयति, व्यवस्थामेव दर्शयति। ओजसोऽप्यसरस इति। ओजसोऽप्यसरसो नित्यम् इतरेषां विभाषया। कथयति व्याख्या, इदं वार्तिकं। कथयति, ओजशब्द इति क्यङन्तोऽयं सनाद्यन्त इति धातुत्वाद्वृत्तिः। तत्र ओजशब्दः ओजस्विनि वर्तते इत्यर्थः, एवं खलु। तस्य उदाहरणमग्रे दास्यते। वार्तिकस्य अर्थः अवगतः खलु। नाम ओजसः अप्सरसः, ओजसोऽप्सरसः नित्यं। नाम ओजस् इति शब्दः यः सकारान्तः, सः कर्तृवाचकत्वं यदि भजते, अप्सरस् इति च शब्दः यः सकारान्तः, तस्य च कर्तृवाचकत्वे सति क्यङि नाम क्यं संनियोगशिष्टत्वे, अर्थात् क्यङि परतः नित्यं सकारलोपः भवति इतरेषां विभाषया। तद्विहाय अन्ये ये सन्ति सान्ताः, तेषां तु विभाषया सलोपः अत्र अवगन्तव्यः इति। वा इति यद् प्रकृते अनुवर्तते खलु, तस्याः सा विभाषा व्यवस्थितविभाषा वर्तते। देवत्रातो गलौग्राह इत्यादि अवङ्स्फोटायनस्य इत्यादिषु सूत्रेषु अपि च तत्र मध्ये मध्ये बहुत्र अस्माभिः व्यवस्थितविभाषयापि कार्याणि भवन्ति इति पठितं खलु, एवं खलु। इति विशेषः। इदानीम् अग्रे सान्तस्य उदाहरणानि पश्चात् कथयिष्यति। ततः पूर्वं प्रकृते सान्तभिन्नस्य उदाहरणम् उच्यमानं वर्तते। तद् उदाहरणमादौ पश्यामः, ततः सान्तानामपि उदाहरणं पश्यामः, अन्यानि अपि उदाहरणानि क्रमशः अत्र पश्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च तिङन्ते नामधातुप्रकरणस्यास्य अयं पञ्चमः पाठः अस्मत्क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।